इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्यवार्ताः। प्रयागराजे विश्वस्य बृहत्तमस्य आध्यात्मिकस्य सांस्कृतिकस्य च समागमस्य महाकुम्भस्य समापनम् अद्य महाशिवरात्रि पर्वणः शुभदिवसावसरे भविष्यति। लक्षाधिकाः श्रद्धालवः पुण्यावसरेऽस्मिन् त्रिवेणी संगमे पवित्रावगाहनम् अकुर्वन्। भगवते शिवाय समर्पितं महाशिवरात्रि पर्व अद्य सम्पूर्णे हि देशे धार्मिकोत्साहेन समाचर्यते। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च अद्य महाशिवरात्रि पर्वणः पावनावसरे देशवासिभ्यः मङ्गलवचांसि समर्पितवन्तः। सीमासुरक्षा बलेन पठानकोट नगरे अन्ताराष्ट्रिय सीमायाम् एकः पाकिस्तानदेशीयः अवैध प्रवेशकः गोलिकाप्रहारेण मारितः। विदेशमन्त्री डॉ एस जयशंकरः अवोचत् यत् अफ्रीकीय देशानां स्थितिस्थापका पूर्ति श्रृंखलां सुदृढीकर्तुं भारत जापान देशौ सहयोगं कर्तुं शक्नुतः इति। अपि च दुबई ओपन टेनिस प्रतिस्पर्धायाम् अद्य सायंकाले प्रागुपान्त्यचक्रे रोहन बोपन्ना इवान डोडिग इत्यनयोः युगलस्य सामुख्यं जूलियन कैश लॉयड ग्लासपूल इत्यनयोः युगलेन सह भविष्यति। अथ वार्ताः विस्तरेण। प्रयागराजे विश्वस्य बृहत्तमस्य आध्यात्मिकस्य सांस्कृतिकस्य च समागमस्य महाकुम्भस्य समापनम् अद्य महाशिवरात्रि पर्वणः शुभदिवसावसरे भविष्यति। साम्प्रतं यावत् 50,65,कोट्यधिक श्रद्धालवः तीर्थयात्रिणः च गंगा यमुना सरस्वती नदीनां त्रिवेणी संगमस्य विभिन्न घट्टेषु स्नानम् अकुर्वन्। प्रसारभारत्याः अध्यक्षः नवनीत सहगलः उक्तवान् यत् देशस्य संस्कृत्या जनान् संयोजयितुम् आकाशवाणी सर्वदैव प्रमुखां भूमिकां निभालयति तथा च सार्वजनिक प्रसारकरूपेण स्वदायित्वं गभीरतया निर्वहति। महाकुम्भस्य अन्तिमे दिवसे स्वसन्देशे श्री सहगलः उक्तवान् यत् 48 दिवसानां प्रसारणावधौ आकाशवाण्याः कुम्भवाणी इति वाहिन्याः बृहज्जनाः प्रभाविताः। असौ एतदपि उक्तवान् यत् आकाशवाण्याः प्रसारणेन परिलक्षितं यत् श्रोतृजनेषु न केवलं सामान्यजनाः अपितु तीर्थयात्रिणः, सन्ताः, अखाड़ा समूहाः च सम्मिलिताः सन्ति। इस विशेष चैनल कुंभवाणी ने 48 दिनों की एक छोटी सी यात्रा के दौरान बहुत लोगों को छुआ है। आकाशवाणी सभी से जुड़ा रहा है, आम आदमी से लेकर हमारे जो वहाँ महात्मा गण थे, हमारे जो वहाँ अखाड़े आए, हमारे यहाँ वहाँ जो संत जन आए, उन सब से आकाशवाणी जुड़ा रहा है। भारतीय संस्कृति को जन जन तक पहुंचाने में आकाशवाणी की एक भूमिका रही है। प्रसार भारत्याः मुख्य कार्यकार्यधिकारी गौरव द्विवेदी आकाशवाण्याः कुम्भवाणी इति वाहिन्याः प्रयासानां प्रशंसां कृतवान्। असौ उक्तवान् यत् महाकुम्भ कुम्भवाणी इत्येतयोः यात्रा अविस्मरणीया वर्तते। प्रसार भारती के सीईओ होने के नाते मैं ये कह सकता हूँ कि महाकुंभ में आकाशवाणी ने कुंभवाणी के माध्यम से लोक प्रसारक की अपनी भूमिका बखूबी निभाई। इस अवसर पर मैं सूचना एवं प्रसारण मंत्रालय के मंत्री श्री अश्विनी वैष्णव जी और राज्य मंत्री डॉक्टर एल मुरुगन जी का भी आभार व्यक्त करता हूँ और साथ ही प्रसार भारती के अध्यक्ष श्री नवनीत कुमार सहगल जी का भी आभार है। आकाशवाणी की महानिदेशक डॉक्टर प्रज्ञा पालीवाल गौड़ और कुंभवाणी की पूरी टीम को मेरी ओर से विशेष धन्यवाद। आकाशवाण्याः महानिदेशिकया डॉक्टर प्रज्ञा पालीवाल गौड़ इत्यनया अपि अल्पसमये बृहत् संख्यायां श्रोतृजनानां प्रापणाय कुम्भवाणी इत्येतस्याः वाहिन्याः अधिगता सफलता प्रशंसिता। असौ एतदपि कथितवती यत् जनेषु जीवने महाकुम्भ कुम्भवाणी इत्येतयोः महत्वपूर्णः प्रभावः जातः। इस ऐतिहासिक और महत्वपूर्ण आयोजन में
यह हमारा एक छोटा सा प्रयास था जिसे आप लोगों के स्नेह ने हम सब के लिए अविस्मरणीय बना दिया। इस महाकुंभ में आकाशवाणी की यह यात्रा आज अपने अंतिम पड़ाव पर पहुंच चुकी है। आकाशवाणी की कुंभवाणी टीम को विशेष साधुवाद, जिन्होंने पूरी निष्ठा और पूरी तन्मयता से अपने परिवार से, अपने घर से दूर रहते हुए कुंभवाणी के श्रोताओं को ही अपना परिवार माना और पूर्ण सफलता से कुंभवाणी के प्रसारण को एक नई ऊंचाई दी। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र प्रसारिते। भगवते शिवाय समर्पितं महाशिवरात्रि पर्व अद्य सम्पूर्णे हि देशे शिवालयेषु धार्मिकोत्साहेन समाचर्यते। श्रद्धालवः प्रार्थनानां, मन्त्राणां च माध्यमेन अथ च व्रतेन, ध्यायेन, गीतैः भगवन्तं शिवं प्रति स्वश्रद्धां, भक्तिं च प्रदर्शयन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनकरः, प्रधानमन्त्री नरेन्द्र मोदी च अद्य महाशिवरात्रि पर्वणः पावनावसरे देशवासिभ्यः मंगलवचांसि समर्पितवन्तः। एकस्मिन् सामाजिकान्तर्जालीय सन्देशे राष्ट्रपतिना लिखितसन्देशः प्रसारितः यत् सर्वेषु नागरिकेषु देवाधिदेवस्य महादेवस्य आशीर्वादः विराजते। भारतं च प्रगतिपथे नैरन्तर्येण वर्धमानं स्यादिति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी भगवते शिवाय समर्पितः अयं दिव्यकरः दिवसः नागरिकाणां कृते सुखं, समृद्धिं, सुस्वास्थ्यं च आनयति इति प्रार्थनां प्रकटितवान्। अत्रावधौ उपराष्ट्रपतिः जगदीप धनखडः अपि सम्प्रार्थितवान् यत् पवित्रोत्सवोऽयं आत्मनः अन्वेषणस्य, आध्यात्मिक जागरूकतायाः च प्रतीको विद्यते, यो हि नागरिकान् ज्ञानप्रवाहस्य, धैर्यस्य, अनुकम्पायाः च मार्गेण गन्तुं प्रेरयति इति। अवधेयं वर्तते यत् मध्यप्रदेशे महाशिवरात्रेः पावनावसरे सर्वेषु प्रमुखेषु मन्दिरेषु भक्तानां सम्मर्दः दृश्यते। अस्माकं वार्ताहरः ज्ञापितवान् यत् महादेवस्य ज्योतिर्लिङ्गयोः महाकालेश्वर ओंकारेश्वरयोः अद्य प्रातः कालादेव भक्तानां दीर्घा पङ्क्तिः दृश्यते इति। सीमा सुरक्षा बलेन BSF इत्यनेन अद्य प्रातःकाले पठानकोटनगरे अन्ताराष्ट्रिय सीमायाम् अवैध प्रवेशस्य प्रयासं विफलीकृत्य एकः पाकिस्तानदेशीयः अवैध प्रवेशकः गोलिकाप्रहारेण मारितः। अस्माकं वार्ताहरः सूचितवान् यत् BSF इत्येतस्य सैनिकाः पठानकोट क्षेत्रस्य ताश्पतन सीमा उपरक्षणस्य समीपे सीमापारं प्रातःकाले शंकास्पदं गतिम् अपश्यन् इति। एकः अवैध प्रवेशकः सीमापारं कुर्वन् दरीदृष्टः। सीमारक्षकबलस्य जागरूकैः सैनिकैः च प्रतिरोधितः। यदा अवैध प्रवेशकः न अवधानं दत्त्वा अग्रे गच्छन् आसीत् तदा सैनिकाः तं निष्प्रभावी कृतवन्तः। विदेशमन्त्री डॉ एस जयशंकरः अवोचत् यत् अफ्रीकीय देशानां कृते महत्वपूर्ण उदीयमान क्षेत्रेषु स्थिति स्थापकता आपूर्ति श्रृंखलां सुदृढीकर्तुं भारत जापान देशौ सहयोगं कर्तुं शक्नुतः इति। केन्द्रीय गृहमन्त्री भाजपा दलस्य वरिष्ठ नेता च अमित शाहः उक्तवान् यत् वित्तमन्त्रिणा निर्मला सीतारामन् इत्यनया प्रस्तुतं वित्त संकल्पनापत्रं मध्यमवर्गेभ्यः, कृषकेभ्यः, सूक्ष्म लघु मध्यमोद्योगेभ्यश्च लाभप्रदमासीत्। महाशिवरात्रि पर्वणः शुभावसरे संगमे पवित्रावगाहनं कृत्वा प्रत्यागतानां महाकुंभ श्रद्धालूनां सौकर्यार्थं रेलविभागेन अद्य मध्याह्ने 12 वादनं यावत् प्रयागराजस्य विभिन्नेभ्यः रेलस्थानकेभ्यः 94,100 यावत् बाह्य रेलयानानां सञ्चालनं विहितम्। रेलमन्त्रालयेन प्रतिपादितं यत् एतैः रेलयानैः भूयोऽपि 10 लक्षाधिकाः यात्रिणः स्वयात्रां सम्पूरितवन्तः। रेलविभागः अद्य प्रयागराजतः प्रायशः 350 रेलयानानि प्रचालयिष्यन्ति।
दुबई ओपन टेनिस प्रतिस्पर्धायाम् अद्य सायंकाले प्रागुपान्त्यचक्रे रोहन बोपन्ना इवान डोडिग इत्यनयोः युगलस्य सामुख्यं जूलियन कैश लॉयड ग्लासपूल इत्यनयोः युगलेन सह भविष्यति इति वार्ताः।